श्री गणेशाय नमः। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम्। पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत्। सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः। शिक्ष्येत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासे नहि विश्वासः कदा रुद्धो भविष्यति। कीर्तनीये मतो बाल्यात् हरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः। गायन्ति भक्तिभावेन हरेर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः। काचार्थं विस्मृतं रत्नं हरेर्नामेव केवलम्। दीयतां दीयतां कर्णो नीयतां नीयतां वचः। गीयतां गीयतां नित्यं हरेर्नामेव केवलम्। त्रिणीकृत्य जगत् सर्वं राजते सकलोपरि। चिदानन्दमयं शुद्धं हरिर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम्। पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत्। सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः। शिक्ष्येत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासे नहि विश्वासः कदा रुद्धो भविष्यति। कीर्तनीये मतो बाल्यात् हरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः। गायन्ति भक्तिभावेन हरिर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः। काचार्थं विस्मृतं रत्नं हरिर्नामेव केवलम्। दीयतां दीयतां कर्णो नीयतां नीयतां वचः। गीयतां गीयतां नित्यं हरिर्नामेव केवलम्। त्रिणीकृत्य जगत् सर्वं राजते सकलोपरि। चिदानन्दमयं शुद्धं हरिर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम्। पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत्। सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः। शिक्ष्येत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासे नहि विश्वासः कदा रुद्धो भविष्यति। कीर्तनीये मतो बाल्यात्
धरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरेर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः काचार्थं विस्मृतं रत्नं हरेर्नामेव केवलम्। दीयतां दीयतां कर्णो नियतां नियतां वचः गीयतां गीयतां नित्यं हरेर्नामेव केवलम्। त्रीणीकृत्य जगत् सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं हरेर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम् पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत् सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः शिक्षेत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासे नाहि विश्वासः कदा रुद्धो भविष्यति कीर्तनीये मतो बाल्यात् धरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरिर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः काचार्थं विस्मृतं रत्नं हरिर्नामेव केवलम्। दीयतां दीयतां कर्णो नियतां नियतां वचः गीयतां गीयतां नित्यं हरिर्नामेव केवलम्। त्रीणीकृत्य जगत् सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं हरिर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम् पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत् सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः शिक्षेत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासे नाहि विश्वासः कदा रुद्धो भविष्यति कीर्तनीये मतो बाल्यात् धरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरिर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः काचार्थं विस्मृतं रत्नं हरिर्नामेव केवलम्। दीयतां दीयतां कर्णो नियतां नियतां वचः गीयतां गीयतां नित्यं हरिर्नामेव केवलम्। त्रीणीकृत्य जगत् सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं
हरिर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम्। पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत्। सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः। शिक्षेत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासेन हि विश्वासः कदा रुद्धो भविष्यति। कीर्तनीये मतो बाल्यात् हरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः। गायन्ति भक्तिभावेन हरिर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः। काचार्थं विस्मृतं रत्नं हरिर्नामेव केवलम्। दीयतां दीयतां कर्णो नियतां नियतां वचः। गीयतां गीयतां नित्यं हरिर्नामेव केवलम्। त्रिणीकृत्य जगत् सर्वं राजते सकलोपरि। चिदानन्दमयं शुद्धं हरिर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम्। पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत्। सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः। शिक्षेत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासेन हि विश्वासः कदा रुद्धो भविष्यति। कीर्तनीये मतो बाल्यात् हरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः। गायन्ति भक्तिभावेन हरिर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः। काचार्थं विस्मृतं रत्नं हरिर्नामेव केवलम्। दीयतां दीयतां कर्णो नियतां नियतां वचः। गीयतां गीयतां नित्यं हरिर्नामेव केवलम्। त्रिणीकृत्य जगत् सर्वं राजते सकलोपरि। चिदानन्दमयं शुद्धं हरिर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम्। पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत्। सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः। शिक्षेत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासेन हि विश्वासः कदा रुद्धो भविष्यति। कीर्तनीये मतो बाल्यात्
धरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरेर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः काचार्थं विस्मृतं रत्नं हरेर्नामेव केवलम्। दीयतां दीयतां कर्णो नियतां नियतां वचः गीयतां गीयतां नित्यं हरेर्नामेव केवलम्। त्रीणीकृत्य जगत् सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं हरेर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम् पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत् सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः शिक्षेत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासे नाहि विश्वासः कदा रुद्धो भविष्यति कीर्तनीये मतो बाल्यात् धरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरिर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः काचार्थं विस्मृतं रत्नं हरिर्नामेव केवलम्। दीयतां दीयतां कर्णो नियतां नियतां वचः गीयतां गीयतां नित्यं हरिर्नामेव केवलम्। त्रीणीकृत्य जगत् सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं हरिर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम् पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत् सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः शिक्षेत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासे नाहि विश्वासः कदा रुद्धो भविष्यति कीर्तनीये मतो बाल्यात् धरेर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरिर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः काचार्थं विस्मृतं रत्नं हरिर्नामेव केवलम्। दीयतां दीयतां कर्णो नियतां नियतां वचः गीयतां गीयतां नित्यं हरिर्नामेव केवलम्। त्रीणीकृत्य जगत् सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं
हरिर्नामेव केवलम्। मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम्। पावनं पावनेभ्योऽपि हरिर्नामेव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत्। सत्यं सत्यं पुनः सत्यं हरिर्नामैव केवलम्। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः। शिक्षेत् चेत् सदा स्मर्तुं हरिर्नामेव केवलम्। निःश्वासे नहि विश्वासा कदा रुद्धो भविष्यति। कीर्तनीये मतो बाल्यात् हरिर्नामेव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जनाः। गायन्ति भक्तिभावेन हरिर्नामेव केवलम्। अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः। काचार्थं विस्मृतं रत्नं हरिर्नामेव केवलम्। दीयतां दीयतां कर्णो नीयतां नीयतां वचः। गीयतां गीयतां नित्यं हरिर्नामेव केवलम्। त्रिणीकृत्य जगत् सर्वं राजते सकलोपरि। चिदानन्दमयं शुद्धं हरिर्नामेव केवलम्।